ओम श्री गणेशाय नमः। सद्गुरुजनकमलेभ्यो नमः। ओम सरस्वत्यै नमः। श्री परमात्मने नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे नमः। समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयार्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुं नाम सहस्रेण पुरुषस्तोदितः। त्वमेव चार्चन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन्निस्तुन्नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एकमे सर्वधर्माणां धर्मोत्तमो मतः यद्भक्त्या पुण्डरीकाक्षं सत्त्वे चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यपिता। यथा सर्वाणि भूतानि भवन्त्यागियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेयुक्षे तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णोर्नाम सहस्रं मे शृणुपाभयापहम्। यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते। ओम विश्वं विष्णुर्वकटकारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षरेव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतानिद्रव्यः शम्भवो भावनो भर्ता प्रभुः प्रभु ईश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महाशनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ट स्तवीरो धूर्वः अग्रायः शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभुस्त्रीकौब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतात्मान् सुरेशः शरणं शर्म विश्वरेदा प्रजाभवः असंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकविर्मेयात्मा सरयोगिनीश्रतः वसूर्वः सुमनः सत्यः सम्मात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिः शुचिश्रुवाः अमृतः शाश्वतः स्थाणुवरारोः महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्गङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष शुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्दष्टं चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनगो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरुजितः अतीन्द्रः संग्रह सर्गो दत्तात्मा नियमो यमः वेदो वैद्य सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाविद्र महाब्रियो महाशक्र महादुतिः अनिर्देशस्वपः श्रीमान् मे आत्मा माद्रिद्रगा मये श्वासो मयि वृता श्रीनिवास सदां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्बतिः
मरीचिदं नो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वद्रक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मत्सहस्ता विश्रात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्यपराक्रमः निमिषो निमिषसृग्भिः राजवाचस्पतिरुदायभिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवर्तः संप्रमर्दनः अह संवृतको वैर्नलनीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विशुद्रग्विस्विभो सत्कृता सत्कृता साधु जहुन्नारायणो नरः असंख्येयो प्रेमात्मा विशिष्ट शिष्टगच्छिजे सिद्धार्थ सिद्धसंकल्प सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषभ्रुवा वृषोदरः वर्धनो वर्धमानस्य वियुक्तः श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बहुद्रुपः सुविशिष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रचन्द्रांशुभास्कराद्युतिः अमृतांशुद्भवो भानो शशिबिन्दुः सुरेशरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूद्भव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतः कान्तः कामः कामप्रदः प्रभो युगादिकृतियुगावर्तो नैगमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितन्दञ्जितः इष्टविशेषशिशेष्टः शिखण्डीनौसो वृषः क्रोधः क्रोधकृतकृता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वाश्वानुजः अपां दिदिष्टानप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दरो दूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः सौरीर्जनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत् महरिद्धिरिद्धो वृद्धात्मा माक्षो गरुडध्वजः अतुलः सर्वो भीमः सम्यज्ञो हविर्हरिः सर्वलक्षण्यो लक्ष्मीवान् स्मृतिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरो सा मयिधरो महाभागो वेगवान्मितासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः सस्थानः स्थानदो दूर्वः परिरिद्धि परमेश्वरतुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविरुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवृतो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वैर्धोषजः ऋतुषुदर्शनः कालः परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणो प्रमाणं बीजमभ्यम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्वीर्णस्तविष्टो भूधर्मयुगो महामघः नक्षत्रनेमि नक्षत्रे क्षमा श्यामः समीहनः यज्ञो महेजस्य कृतो सत्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृता सुमुखः सूक्ष्मः शुकोगः सुखदः सुहृदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः शवशो व्यापी नैकात्मा नैकक्रमकृतः वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदक्षरम् अक्षरम् अविज्ञाता सहस्रान्तर्विधाता कृतलक्षणः गवस्थनेमिः स्वस्थस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवव्रतगुरुः पुत्रो गोप्तृगुप्ता ज्ञानगम्य पुरातनः शरीरभूतभृतभोक्ता कवीन्द्रो भूरिदक्षिणः सोमवो अमृतभः सोमः पुरुषोत्तमः विनोजत जयः सत्यछन्दो दाशारः शास्ताम्बते जीवो विनीता साक्षी मुकुन्दो मितिविक्रमः अम्बो निदन्तात्मा महोदधि स्यन्तकः अजोमारः स्वाभाव्यो जीता मित्रप्रमोदनः आनन्दो नन्दो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपस्थितसादक्षो महासंघः कृतान्तकृतः महावराहो गोविन्दः सुषेणकनकान्गदे गुह्योगवीरो गहनो गुप्तचक्रगदाधरः वेदासाङ्गोजितः कृष्णो दृढः संकृष्णो अच्युतः वरुणो वारुणो वृक्षः साक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः
सुधन्वाखण्डपरशुधारणो दृढप्रदः दिविस्पृक् सर्वद्रव्यासो वाचस्पत्रियो निजः त्रिशामाशां घोषां निवारणं वेशं बीजः संन्यासकृशम्बशान्तो निष्ठा शान्तिपरायणं सुवाङ्गः शान्तिदः श्रेष्ठा कुमुदः कुकुलेश्यः गोहितो गोप्तृगोप्ता वृषभाक्षो वृषप्रियः अनिवृत्ति निवृत्तात्मा संक्षेप्ता सेन कृष्णवे श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदासीसा श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीग्रहः श्रेयः श्रीमालोक्त्र्यासरः स्वक्षासंगः सदानन्दो नन्दज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सद्कीर्तिश्च संशयः उदीर्ण सर्वतः सुनिजः शाश्वतस्थिरः भूष्यो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्यमान् अर्चितः कुम्भो शुद्धात्मा विशोधनः अनिरुद्धो प्रतीरथः प्रद्युम्नो मित्रविक्रमः कालनेमिनिः वीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिया हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशपूर्वेष्णो अनंतो धनंजय ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिय महाकर्मो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्ञ महायज्ञो महाहवेः स्तभ्य स्तप्रिय स्तोत्रम स्तुति स्तोतारण प्रिय पूर्णपुरिता पुण्य पुण्यकीर्तिर्नामय मनोजस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हवेः सद्गति सद्गति सत्ता सद्भूति सत्परायणः सुरसेनो यदुशेष सन्निवासो सुयामुनः भूतावासो वासुदेव सर्वासु नीलयो नलः दर्पः दर्पतो दृप्तो दुर्धरो अतपराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति मूर्तिमान् अनेकमूर्ति व्यक्तः सद्मूर्ति सदासनः एकोनेकः सः किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमांगो वरांगजन्नांगदे विरहा विस्मः शून्यो घृता शिरश्चलशलः अमानिमान दोमान्यो लोकस्वामी त्रिलोकद्रगः सुमेधा मेजदो धन्य सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सरसस्वृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैक्संगो गदाग्रजः चतुर्मूर्तिश्च चतुर्बाहुश्च चतुर्व्यूहुश्च चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरधिकर्मः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुवांगो लोकसारंग सुदंदुस्तंदुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्नाभ सुलोचनः अर्को आसन श्रृंगी जयंत सरविजयी स्वर्णबिंदुशोभ्यः सर्वभागी सुरेश्वर मार्दो महाकृतो महाभूतो महानिधिः कुमुदः कुन्द्रः कुन्दः पर्जन्यपानो नलनीलः अमृतासो अमृतभो सर्वज्ञ सर्वतोमुखः सुलभः सुवृद्धः सिद्धः शत्रुजातः शत्रुजित् शत्रुतापनः न्योग्रो दोदुम्रो अश्वचारणाग्निशूदनः सहसारथी सप्तजीव सप्तेदा सप्तवाहनः अमूर्ति नगो चिन्त्यो भयकृत भयनाशनः अणुदृगस्थूलो गुणभ्रम निर्गुणो महान् अधृतः स्वधृतः स्वास्य प्रागवंशो वंशवर्धनः भारभृतगतिरो योगी योगी सहस्रकामदः आसमा समण श्याम सुवर्णो वायुवाहन धनुर्धरो धनुर्वेदो दंडो दैमीताय दमः अपराजिता सरसो नियंता नियमो यमः सत्वान् सात्विक सत्य सत्यधर्मपरायणः अभिप्राय प्रियारूढ़ प्रियकृतकीर्तिवर्धन विहाय सकतिर्ज्योति श्रुचिर्विगो रविरोचन सूर्य सविता रविलोचन अनंतो हुत भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्वीर्ण सदामृति लोकाधिष्ठानमद्भूतः सनात सनातनतमः कपिलः कपिलभ्यः स्वस्तितः स्वस्तिकृ स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्र कुंडली चक्री विक्रमोर्जी शासनः शब्दादिकः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेश्लो दक्षो दक्षिणः शिवणाम्बरः विद्युत्तमो विद्युभय पुण्यश्रवणकीर्तनः उत्तरायणो दुष्कृत्या पुण्यो दुःखस्वप्रणाशनः विरहारक्षणः सन्तो जीवनः प्रस्थितः अनन्तरूपो अनन्तश्रीजित्मन्युर्भयापः चतुर्षो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्वो लक्ष्मी सुविरो रुचिराङ्गदः जननो जन्म जन्मविधिम जन्मदिभीम पराक्रमः आधार नीलयो दाता पुष्पाश प्रजाग्रह ऊर्ध्वा सत्पदाचार प्राणद प्रणः प्रमाणं प्राणनीलः प्राणव्रत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः भूर्भुवः स्वस्तविस्तारः सविता प्रपितामहः
यज्ञो यज्ञपतुर्यज्ञांगो यज्ञवाहन यज्ञव्रत यज्ञकृत यज्ञ यज्ञभुग यज्ञ साधन यज्ञांतकृत यज्ञ गुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखान सामगायन देवकी नंदन सृष्टा श्रीश पापनाशन शंखवृंदकी चक्री सारंग धनवागदाधर रथांगपाणिशोभय सर्वप्रणायुध ओं नमः इदं कीर्तिनश्च केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकृतितं यो इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वमूत्रे च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियः विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यः सदोत्थाय शुचिस्तगतमानसः सहस्रं वासुदेवस्य नाम्नाम् एतत् परिकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्रधान्यमेव च अचलां श्रेयमाप्नोति श्रेयः प्राप्नोति उत्तमं न भयं क्वचित् नाप्नोति प्रियं तेजस्विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्तः रोगार्थो मुचेत् रोगात् बद्धो मुचेत् बन्धनात् भयान् मुचेत् भीतस्तु मुचेदापनापदः दुर्गाणि दरिद्रासु पुरुषोत्तमः स्त्वं नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मृत्यो वासुदेवपरायण सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं सत्त्वं ध्यान श्रद्धा भक्तिसमन्वितः विज्येतात्म सुख शांति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मार्तस्यं लुडोहो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योः सचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधि वासुदेवे शिवरेण विदतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरग्राक्षजं जगद्वसे वर्तेदं कृष्णजसराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृति वासुदेवात्मकान्यौ क्षेत्रं क्षेत्रज्ञेव च सर्वागमानाम् आचारः प्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य प्रभुच्युतः ईशो पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं पृथग्भूतान्येकशः त्रिलोकान् व्याप्य भूतात्मा भूडङ्गे भूगभ्यः इमं सत्त्वं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य चेत्पुरुषः श्रेयः प्राप्नुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभाप्यं भजन्ति ये पुष्काक्षं न ते यान्ति पराभवम् ओं जय ओं तत्सदिति श्रीमहाभारते सत्साहस्रां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्।